गुरुभ्यो नमः हरि ओम। एकै गोवै जनतायामिन्द्रः एकं वा एतावीन्द्रमभिसगुंसनुतः यौ उद्भौ सगुंसनुतः प्रजापतिर्वा एष विजायते यद्यज्ञः तस्य ग्रावा नो दन्ताः अन्यतरं वा एते सगुंसन्वतोर्निर्भप्सति पूर्वे नोपसृत्या देवता इत्याहुः पूर्वोपसृतस्य वै श्रेयान्भवति एति वन्द्याज्यानि भवन्त्यभिजित्ये मरुत्वदीः प्रतिपदः मरुतो वै देवानामपराजितमायतनम् देवानामेवापराजित आयतने यतते उभे बृहद्रथन्तरे भवतः इयं वा वरथन्तरम् असौ बृहत् आभ्यामेवैनमन्तरेति वाचश्च मनसश्च प्राणाच्च बाणाच्च दिवश्च पृथिव्याश्च सर्वस्माद्वित्ताद्वेद्यात् अभिवर्तो ब्रह्म सामं भवति सुवर्गस्य लोकस्याभिवृत्ति अभिजिद्भवति सुवर्गस्य लोकस्याभिजित्ये विश्वजिद्भवति विश्वस्य जित्ये यस्य भूयागुंसा यज्ञक्रतवैत्याहुः स देवता वृन्द इति यद्यग्निष्टोमः सोमः परस्तात् स्यात् उख्यं कुर्वीत यद्युख्यः स्यात् अधिरात्रं कुर्वीत यज्ञक्रतुभिरेवास्य देवता वृन्दे यो वै छन्दोभिरभिभवति स सगुंसन्वतोरभिभवति संवेशायत्वोपवेशायत्वेत्याह छन्दागुंसि वै संवेश उपवेशः छन्दोभिरेवास्य छन्दागस्य विभवति इष्टर्गो वा ऋत्विजामध्वर्युः इष्टर्गः खलु वै पूर्वोष्टुः क्षीयते प्राणापानो मृत्योर्मापादमित्याह प्राणापानयोरेव श्रूयते प्राणापानो मामाहाशिष्टमित्याह नैनं पुरायुषः प्राणापानो जहितः आर्तिं वा एते नियन्ति येषां दीक्षितानां प्रमीयते तैयत ववर्जेयुः क्रूरकृतामिवेषां लोकस्यात् आहरदहेति ब्रूयात् ॐ।